ఓం గణానాన్వా గణపతిగో హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పద ఆనశృణ్వన్నోతిభిస్సీదసాదనం శ్రీమహాగణాధిపతయే నమః ప్రణో దేవీ సరస్వతీ వాజేభిర్వాజనేవతీ ధీనామ విత్రిజవతు శ్రీమహాసరస్వత్యై నమః గురుర్బ్రహ్మ గురుర్విష్ణుర్గురుర్దేవో మహేశ్వరः గురుస్సాక్షాత్ పరబ్రహ్మ తస్మై శ్రీ గురుభ్యో నమః హరి ఓం నోరీరిషోమాపరాధాః ఏన సపత్నాపదేశమంత్రిద్రాగ్నిభ్యామో బాధామహే రుద్రా ఆదిత్యాపరిస్పృశమోగ్రంజేత్తారమధరాజమక్రన్న అర్వానంజమింద్రముదో హవామహే యో గోజిధానయుధశ్వాజీద్యాయమున్నో యజ్ఞం వహవేజుషస్వాస్య కుర్మో హరివో మేదినన్వా దేవీం వాజమజనయంత దేవాస్తాం విశ్వరూపాః పటవో వరందే సానో మంద్రేడమూర్జన్వహానాథేనుర్వాగస్మానపసుష్టుతైతు అయం ముహూర్తః సుముహూర్తోస్తు శివో నామ రూపాభ్యాం యా దేవీ సర్వమంగళాలయోస్మరణాత్మతాం సర్వలోకమంగళం శుక్లాంబరధరం విష్ణుం సత్యపంచతుర్భుజం ప్రసన్నవదధ్యాయేత్ సర్వవిఘ్నోపశాంతయే తదేవ లగ్నం సుదినంత దేవతారాపరం దైవ లక్ష్మీపదే దేంఘ్రయగం స్మరామి యోగేశ్వర కృష్ణోత్తరస్థో భగవాన్ మంగళాయుధనం హరి లాభస్తేజాం శ్రీరామం భూజో భూజో మంగళమాంగళ్యే శివే సర్వార్ధసాధకే శరణ్యే త్రయంబకే దేవి నారాయణి నమోస్తుతే నమః ఉమామహేశ్వరాభ్యాం నమః వాణీహిరణ్యగర్భాభ్యాం నమః అరుంధదేవసిద్ధాభ్యాం నమః శ్రీ సీతారామాభ్యాం నమః సర్వేభ్యో మహాజనేభ్యో బ్రాహ్మణేభ్యో వేద్విభ్యో జగద్గురుభ్యో నమో నమః अजम मुहूर्त शुभ मुहूर्तोस्तु आजम्या केशवाय स्वाहा। अस्मिन् वर्तमान व्यवहार चांद्रमानेन विश्वावसनाम संवत्सरे दक्षिणाजने हेमंत मार्गशिरमासे शुक्लपक्षे षष्ठ्यां वासरः सौम्यवासरे श्रवणनक्षत्रे वृद्धियोगे कौलवकर्ण एवं विशेषनिष्ठायां शुभतिथौ श्रीपरमेश्वरमुद्दिश्य परमेश्वर प्रीत्यर्थं श्रीमान् श्रीपदः वाकण्डोद्गोत्रोद्भवस्य वांकडोद्गोत्रोद्भवस्य सीना नायक नामधेयस्य धर्मपत्न्याः लक्ष्मी नामधेयवत्याः यजमानस्य कुमारस्य संतोष नामधेयस्य ऋषिकेश नामधेयस्य यजमानस्य माधव लक्ष्मीभाई नामधेयवत्याः शरीरे संपूर्ण आजुर आरोग्य ऐश्वर्याभिवृद्ध्यर्थं कृष्ण नामधेयस्य अंजलि नामधेयवत्याः निलेश नामधेयस्य सह कुटुंबानाम् आयुष्याभिवृद्ध्यर्थं काशीपसगोत्रोद्भवस्य वेंकट सत्यवंशी कृष्ण नामधेयस्य वेंकटेश्वरराव नामधेयस्य सह कुटुंबानाम् आयुष्याभिवृद्ध्यर्थं श्रीमान श्रीमतः गोत्रः पैडिपाल गोत्रः वेंकटेश्वर नामधेयः शांतिप्रिया नामधेयः दुर्गा नामधेयवत्याः सह कुटुंबानां बलिशेट्ल गोत्रः गणपतिराव नामधेयः ललिता कुमार नामधेयः धनुष कुमार नामधेयः सह कुटुंबानां रेचर्ल गोत्रः सूर्यबाबु नामधेयः वेंकटेश्वर नामधेयः नागराज नामधेयः फणिनामधेयः सह कुटुंबानां पैडिपाल गोत्रः वीरजगन्नाथराव नामधेयः तुलसी नामधेयः नागसुब्रह्मण्येश्वरी नामधेयवत्याः सह कुटुंबानां चन्नमल्ल गोत्रः योगी वेंकटबाबा नामधेयः सह कुटुंबानां तरशुक्ल गोत्रः ईश्वरचंद्र विद्यासागर नामधेयः मौलिक नामधेयवत्याः सह कुटुंबानां कोनाल गोत्रः बिंदुप्रिया नामधेयः साई फणीन्द्र नामधेयः अक्षय नामधेयः सह कुटुंबानां पंचांगुल गोत्रः फणीन्द्र नामधेयः हेमश्री नामधेयवत्याः सह कुटुंबानां मारुट्ल गोत्रः उमा माधुरी नामधेयवत्याः सह कुटुंबानां रेचर्ल गोत्रः सरस्वती नामधेयः सीता महालक्ष्मी नामधेयवत्याः सह कुटुंबानां चिट्टिल गोत्रः निरंजन राव नामधेयः कनकलक्ष्मी नामधेयवत्याः सह कुटुंबानां दर्मिल गोत्रः राजेश नामधेयः सह कुटुंबानां वेल्लंकुल गोत्रः श्रीनिवासराव नामधेयः सह कुटुंबानां पैडिपाल गोत्रः विजयलक्ष्मी नामधेयः श्रीनिवासराव नामधेयः सह कुटुंबानां चंद्रकुल गोत्रः गणेश नामधेयः सह कुटुंबानां जनकुल गोत्रः अशोक नामधेयः कोटेश्वरराव नामधेयः सह कुटुंबानां मिथुन उद्दंडट्ल गोत्रः लोकेश नामधेयः पावन नामधेयवत्याः सह कुटुंबानां मिथुनकुल गोत्रः भानुप्रकाश नामधेयः मल्लेश्वरी नामधेयवत्याः सह कुटुंबानां चन्नमल्ल गोत्रः विष्णुप्रिया नामधेयः सह कुटुंबानां कौलिन्यस गोत्रः रामनाथ शर्मा नामधेयः सह कुटुंबानां भारद्वाज गोत्रः चिरंजीवी विनोद कुमार नामधेयः सह कुटुंबानां कौलिन्यस गोत्रः वेंकटेश्वर सूर्यकिरण नामधेयः सह कुटुंबानां मैत्रेय महर्षि गोत्रः तिलक नामधेयः शैलजा नामधेयः सह कुटुंबानां पैडिपाल गोत्रः गंगाधरराव नामधेयः मंगम्म नामधेयवत्याः सह कुटुंबानां पैडिपाल गोत्रः वरप्रसादराव नामधेयः नागलक्ष्मी नामधेयः भरतराज कृष्ण नामधेयः अतिशीघ्र में कल्याण प्राप्ति सिद्ध्यर्थं पैडिपाल गोत्रः रामकृष्ण नामधेयः जयकृष्ण नामधेयः सह कुटुंबानां मुद्रोल गोत्रः रामस्वामी नामधेयः जानकी देवी नामधेयः सह कुटुंबानां पैडिपाल गोत्रः वेंकटेश नामधेयः कुमारी नामधेयवत्याः नागुल गोत्रः वेंकटेश नामधेयः कुमारी नामधेयवत्याः सह कुटुंबानां पैडिपाल गोत्रः రామస్వామి జానకీదేవి సహ కుటుంబానాం అందరూ కూడా ఒకసారి
नानुगोळ गोत्रः किशोरबाबु नामधेयः सुनीता नामधेयवत्याः रेण्या वेङ्कटतन्मं नामधेयः पूजा श्रीदुर्गा नामधेयः नागेश्वरगोत्रः रविचन्द्र नामधेयः नामधेयवत्याः सहकुटुम्बानां भारद्वाजगोत्रः रामकृष्णनामधेयः सहकुटुम्बानां दत्तकुलगोत्रः वेङ्कटेश्वर अप्पाराव नामधेयः सहकुटुम्बानां मिर्यालगोत्रः చెప్తామది మిర్యాలగోత్రः రవికుమార్ నామధేయः सहकुटुम्बानां వెన్నకులగోత్రः శేషగిరిరావు నామధేయः सहकुटुम्बानां भारद्वाजगोत्रः कृष्णमानसा नामधेयवत्याः सहकुटुम्बानां बलिशेट्लगोत्रः गणपतिराव नामधेयः ललिता नामधेयः सहकुटुम्बानां पैडिपालगोत्रः हेमाद्रिनामधेयः सहकुटुम्बानां मुदिनोळ्ळगोत्रः रामकृष्णनामधेयः जयकृष्णनामधेयः सहकुटुम्बानां तिलक सुजल मैत्रेय महर्षि गोत्रः तिलक नामधेयः शैलज नामधेयः सह सुजल अन्नारा शैलज अन्न सुजला नामधेयवत्याः सहकुटुम्बानां అందరూ కూడా ఒకసారి మనసులో శ్రీమాన్ గోత్రః మీ గోత్రం పేరు తెలుసుకోండి, నామధేయః మీ యజమాని పేరు చెప్పుకోండి, సహకుటుంబానాం మీ కుటుంబంలో ఉన్నటువంటి వాళ్ళందరి పేర్లు కూడా చెప్పుకోండి. అందరూ కూడా చెప్పండి. అస్మాకం सहकुटुम्बानां क्षेम स्थैर्य धैर्य विजय अभय आयुः आरोग्य ऐश्वर्य अभिवृद्धि सिद्ध्यर्थं धर्मार्थ काममोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं इष्टकाम्यार्थ सिद्ध्यर्थं मनोवांछ मनोरथ कार्य अनुकूलता सिद्धि द्वारा मम जनन समये संभावित कुजदोष कालसर्पदोष सर्पदोष नागदोष निवारण सिद्धि द्वारा मम शरीरे संपूर्ण रोगपीड़ा निवारण सिद्ध्यर्थं जन्म समये संभावित आदित्यादि नवग्रह महर्दशायां अंतर्दशायां विदशायां सूक्ष्मदशायां दशांतर दशादि समये संभावित सकल आदित्यादि नवग्रह पीड़ा परिहार सिद्ध्यर्थं श्रीवल्ली देवसेना समेत सुब्रह्मण्य स्वामी विशेष कल्याण महोत्सवं करिष्ये. अस्य देवदेवस्य अखिलांड कोटि ब्रह्मांड नायकस्य जगत्कुटुंबिनः श्रीवल्ली देवसेना समेत सुब्रह्मण्य स्वामी कल्याण महोत्सवांगत्वेन आदौ निर्विघ्नेन परिसमाप्ति सिद्ध्यर्थं महागणपति पूजां करिष्ये. कलशाराधनं करिष्ये. कलशे गन्धपुष्पाक्षतैरभिर्ष्या कलशस्य हनहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः. मयि महो मयि यशो मयीन्द्रिजं वीर्यम् दाता मृण्मयेनार्हणीया आपैरि प्राह अर्हणीया आपः वरः उत्तरयाभिमन्त्र्य आमा गणकेशदा वर्चसा सगुंसुदपयसा तेजसा च
तम्मा प्रियं प्रजानां कुर्वधिपतिं पशूणां विराजयामुपाचामति पुरस्तादुपरिष्टाच्च विराजो दोहोऽसि विराजो दोहमसि यममपद्याय विराजा शेषं पुरस्तान्निनीयमानमुत्रजानुमन्त्रयते समुद्रं वः प्रहिणोमि स्वायोनिमपि गच्छता अच्छद्रः प्रजया भूया सम्मा परासे चिमत्पयः अत्र वासोदिकं दत्त्वा युवोरच्छिद्रामन्तवो हसर्गाः अवातिरदमृदानि विश्वर्तेन मित्रावरुणा सचेथे స్వామివారి భక్తులు స్వామివారికి నమస్కారం చేస్తూ ఇచ్చినటువంటి మధుపర్కములు యువం వస్త్రాన్ని పీవసావసాథే యువోరచ్చిద్రామంతవో హసర్గాః అవాతిరదమృదాని విశ్వర్తేన మిత్రావృణా సచేథే సుమంగళీరియం వధూరిమా గౌసమేత పశ్కిత సౌభాగ్యమస్యై దత్వా యాధాస్తం విపరే ద్రావిడ కర్ణాటక బానాట పాండిచపునింద ఆంధ్ర హోరదశార్ణ భోజ కుక్కురు గురు గాంధార విదర్భ విదేహ బాహలిక బర్బర కోసల కేక యకుంతల మత్స్యముద్ర పార్శ్వ ఘూర్జర यवन सालु सिंधुत्यादिनेक देश विदेश भाषा भूमिपाल विचित्रते भागीरथी गौतमी नर्मदा यमुना सरस्वती कृष्णवेणी बाहुदा भीमरती तुंगभद्रा मलापहारी कावेरी कृतमाला कौशिकी दंडकी वशिष्ठ प्रवरा काश्मीर सयो सर्वपापः प्रणीता प्रणीताद्यनेक अवसान एकैक यवापकर्ष क्रमेण सर्वराशि अपकर्षित सम्मित काले ब्रह्मलोके नित्यनिवास सिद्ध्यर्थम गंगा वृषलोमभिः नक्षत्र मंडल पर्यन्तं कृतराशैः वर्ष सहस्रावसान एकैक लोमापकर्ष क्रमेण सर्वराशि अपकर्षित सम्मित काले ब्रह्मलोके नित्य श्रीवत्सगोत्रोद्भवाम् अखिलांड कोटि ब्रह्मांड नाजकीं तत्वस्वरूपिणीं सकल सद्गुण संपन्नां श्री देवसेनानां नीं कन्यां तुभ्यं प्रजा सहत्वकर्मभ्यः प्रतिपादयामि इति कन्यामुदकपूर्वं दद्यात् सालंकृत सहिरण्योदक कन्यादानं तुभ्यमहं सम्प्रददे देवस्य त्वा सुप्रसवेश्विनोर्बाहुभ्यां भूष्णो हस्त प्रतिगृह्णामि राजात् वावृणो नयद देवदक्षिणे प्रजापतये कन्यां तेनामृतत्वमस्यां वयोदात्रे वयो मह्यमस्तु प्रतिगृहीत्रे कैदङ्गस्मादात् कामः कामाय कामो दाता कामः प्रतिगृहीता कामकौ समुद्रमाविशा कामेन त्वा प्रतिगृह्णामि कामैतत्ते एषा ते कामदक्षिणां तानस्त्वाङ्गीरसः प्रतिगृह्णातु इति कन्यामुदकपूर्वं दद्यात् पृथिवी ध्रुवं विश्वमिदं जगत् ध्रुवाः पर्वताजमे ध्रुवो राजा विशामयो इह इवैधिमाव्यधिष्ठाः पर्वत इवाविचाचलिः इंद्र इवेह ध्रुवस्तिष्ठा इह राष्ट्रमुधारय अभितिष्ठ पृतन्यतः अधरे सन्तु शत्रवः इंद्र इव वृत्रः तिष्ठा अपः क्षेत्राणि सञ्जयन्नु इंद्र एनमदीधरत् ध्रुवं ध्रुवेन हविषा तस्मै देवाधुब्रुवन् अयं च ब्रह्मणस्पतिः ध्रुवन्ते राजा वृणो ध्रुवं देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवम् अयं मुहूर्तः शुभमुहूर्तो अस्तु मुहूर्तकाले सूर्यादीनां नवानां ग्रहाणां गौरी पूजां करिष्ये घ्रापयामि रमतेस्तत्वात्मने दीपं दर्शयामि वमृतत्वात्मने अमृतोपहार नैवेद्यम् స్వామివారికి అమ్మవార్లిద్దరికి కూడా మాంగళ్య ధారణ జరుగుతుంది. నమస్కారం చేసుకోండి. మాంగళ్య తంతునా నేనా లోకరక్షణ హేతునా కంఠే బధ్నామి శుభగే సాజీవ శరదాం శతం मांगल्य धारण मुहूर्तस्य मुहूर्तो अस्तु मुहूर्तकाले सूर्यादीनां नवानां ग्रहाणाम् अत्यंत आनुकूल्यता फलसिद्धिरस्तु
भद्राक्षदारोपणं करिष्ये प्रजापतिस्त्रियां यशः पुष्कयोर्दधात् सपं कामस्य तृप्तिमानन्दं तस्याग्ने भाजयेहमा पुष्कयोर्निहितः सपः श्रुत्वेव कामस्य तृप्यानि प्रतिग्रहे मनः चित्तमाकूतं वाचः सत्यमशीमहि पशूनागो रूपमन्नस्य यशश्रीश्रगतां मयि यथाहमस्य अदृवग्रस्त्रियै पुमानो यथा स्त्री तृप्यतु पुंसि प्रिये प्रिया एवं भगस्य तृप्यानि यज्ञस्य काम्यः प्रियः तदामीत्यग्निर्वदति तथेति वायुराहतत् अन्तेति सत्यं चन्द्रमाः आदित्यः सत्यमोमिति आपस्तः सत्यमाभरन् यशो यज्ञस्य दक्षिणां प्रजामेकामः समृद्धयताम् प्रजापतिस्त्रियां यशः मुष्कयोर्दधात् सपं कामस्य तृप्तिमानन्दौ तस्याग्ने भाजयेहमा मोदः प्रमोद आनन्दः मुष्कयोर्निहितः सपः श्रुत्वेव कामस्य तृप्यानि प्रतिग्रहे मनसश्चित्तमाकूतौ वाचः सत्यमशीमहि पशूनागो रूपमन्नस्य यशश्रीश्रगतां मयि यथाहमस्य अदृवग्रस्त्रियै पुमानो यथा स्त्री तृप्यदुपगुंसि प्रिये प्रिया एवं भगस्य तृप्यानि यज्ञस्य काम्यः प्रियः तदानीत्यग्निर्वदति तथेति वायुराहतत् हन्तेति सत्यं चन्द्रमाः आपस्तः सत्यमोभिति आपस्तः सत्यमाभरन् यशो यज्ञस्य दक्षिणां पशवो मेकामः समृद्धताम् प्रजापतिस्त्रियां यशः मुष्कयोर्दधात् सपौ कामस्य तृप्तिमानन्दौ तस्याग्ने भाजयेहमा मोदः प्रमोद आनन्दः मुष्कयोर्निहितः सपः श्रुत्वेव कामस्य तृप्यानि प्रतिग्रहे मनः चित्तमाकूतौ वाचः सत्यमशीमहि पशूनागो रूपमन्नस्य यशश्रीश्रगतां मयि यथाहमस्य अग्रवर्गस्त्रियै पुमानो यथा स्त्री तृप्यतु पुंसि प्रिये प्रिया एवं भगस्य तृप्यानि यज्ञस्य काम्यः प्रियः तदानीत्यग्निर्वदति कामः समृद्धयतां तूष्णीं चतुर्भे अन्योन्यो युगपत् यशो मे कामः समृद्धयताम् ओम विराट सुताय नमः ओम पुलकन्या भद्रे नमः ओम महासारस्वत प्रदाय नमः ओम आश्रित किलधा शिखंडकृत केतनाय नमः नंभाय नमः परमनंभाय नमः महानंभाय नमः ओम वृषांकाय नमः ओम कारणोपात्तदेहाय नमः ओम कारणातीत विग्रहाय नमः ओम अनीश्वराय नमः ओम अमृताय ओम वंशवृद्धिकराय नमः वेदवेद्याय नमः ओम अक्षय फलदाय नमः ओम सुब्रह्मण्येश्वर स्वामिने नमः ओम महाबलिये नमः ओम शमत्र पुष्पाक्षरान् समर्पयामि सर्वभूतगण बलाय नमः धूमाघ्रामे बलसानिद्वारा वल्ली देवसेना सुब्रह्मण्येश्वर स्वामिने नमः मधुर फल सहित नारिकेल शेखर सहित कदली फलान् निवेदयामि शुद्ध आचमनीयं समर्पयामि लक्ष्मी मेघोपाया अमृतराज दीपसे जातांच विद्यमानांच प्रदेशस्य प्रतिष्ठिता अधर्मपितुमेघोपाया तथमङ्गमिहाजुषे अतभाजोषीदगनो अभिजन्मस्थितिङ्कृणो शक्यस्य पशुमेघोपाया विपादो ये चतुष्पदः अष्टादशाश्चयैहाग्ने एकेकदशा सुगाः सप्रतदभामेघोपाया एकदभ्यास्तभासदः तानिन्द्रियावतः कुरु सर्वमाजरूपासतां नीराजनन्द्रसजामि नमस्करोमि हर नमः पार्वतीपतये हर हर महादेव తెలియక చేసినటువంటి తప్పులు ఏమన్నా ఉంటే అవన్నీ కూడా క్షమించవలసింది అని స్వామివారికి మీ మనసులో ఉన్నటువంటి కోరిక చెప్పుకోండి. ఓం శ్రీ గురుభ్యో నమః హరి ఓం.